एषा ईपीजी पाठशाला वर्तते। अस्यां सर्वेषां भवतां स्वागतं वर्तते। अहं रामकुमार शर्मा, राष्ट्रीय संस्कृत संस्थानस्य जयपुर परिसरस्य साहित्य विभागे साहित्यस्य आचार्यः। स्वागतं भवताम्। इदानीं साहित्यदर्पणस्य प्रथमपरिच्छेदस्य तृतीयः पाठः समारभ्यते। पाठ्यांशः अत्र अस्ति वामनानन्दवर्धनादिमतस्य खण्डनम्। विश्वनाथेन अस्मिन् प्रसंगे वामनस्य मतम्, आनन्दवर्धनस्य मतम्, कुन्तकस्य मतम्, भोजराजस्य मतम् च खण्डितम्। काव्यविषयकाः ये अत्र सिद्धान्ताः तेषाम् आसन्, तत्र ते सर्वे सिद्धान्ताः कटाक्षिताः विश्वनाथेन। तत्र क्रमेण चलामः वामनमतस्य खण्डनम्। वामनः अलङ्कारशास्त्रे रीतिप्रस्थानस्य प्रवर्तकः आचार्यः। अस्य ग्रन्थः वर्तते काव्यालङ्कारसूत्रम्। अस्मिन् ग्रन्थे वामनेन कथितं रीतिरात्मा काव्यस्य। काव्यस्य आत्मा रीतिः अस्ति। वैदर्भी, गौडी, पांचाली नामिकासु तिसृषु रीतिषु काव्यं तथैव समाहितं वर्तते यथा रेखासु चित्रं भवति। रीतिः काव्यस्य आत्मा कथिता। इदं मतं विश्वनाथेन निराक्रियते। विश्वनाथः वदति रीतिः कथं काव्यस्य आत्मा भवितुम् अर्हति। काव्यस्य शरीरं वर्तते शब्दार्थौ। काव्यस्य शब्दार्थौ शरीरं। शरीरे ये धर्माः भवन्ति ते आत्मशब्देन न वक्तुं शक्यन्ते। यथा शरीरे गौरत्वं भवति, कृष्णत्वं भवति, शरीराश्रिताः कटककुण्डलादयः अलङ्काराः भवन्ति। एते ये सन्ति ते आत्मशब्देन वक्तुं न शक्यन्ते। शरीराभ्यन्तरवर्ती तु तत्त्वविशेषः एव आत्मशब्देन निगद्यते प्रधानभूतः तत्त्वविशेषः, यदर्थं शरीरं भवति। शरीरं येन अनुप्राणितं भवति तदेव आत्मतत्त्वं भवति। तर्हि काव्यस्य शब्दार्थौ शरीरं। रीतिः का भवति? रीतिः उच्यते पदसङ्घटनारीतिः अङ्गसंस्था विशेषवत्। पदानां सङ्घटना, सुप्तिङन्तपदानां सङ्घटना संश्लेषविशेषः, संयोगविशेषः यः अस्ति स एव रीतिपदेन वामनेनापि स्वीकृतः। यथा अस्माकं शरीरे करचरणादयः अवयवाः भवन्ति। एषाम् अवयवानां सन्निवेशविशेषः, एषाम् अवयवानां यः संश्लेषविशेषः शरीरे भवति तादृशः एव पदानां संश्लेषविशेषः सङ्घटनापदवाच्यः काव्ये भवति। तत् संश्लेषणम्
अवयव संश्लेषणम यत वर्तते तदेव संस्थान शब्देनापि निगद्यते। संस्थान शब्द तत्र प्रसिद्ध वर्तते, तो अवयवानां संस्थान विशेषः यथा संश्लेष विशेषः यथा शरीरे भवति तथा पदानां संश्लेष विशेषः शब्दे भवति। एवं काव्यस्य शब्दरूपं यत् शरीरं वर्तते, शब्दार्थो शरीरं, तत्र शरीर घटकः यः अस्ति, शब्दः अर्थात् वाक्यं, शब्द शब्देन वाक्यं ग्राह्यं, यतो हि पद संघटना रीति, तो पदानां संघटना तो वाक्ये एव भवितुम् अर्हति। तो वाक्य रूपः यः शब्दः अस्ति स काव्यस्य शरीरस्य एकदेशभूतः, तेन शब्दरूपेण शरीरेण सम्बद्धा पदसङ्घटनारूपाया रीतिः वर्तते। असौ काव्यस्य आत्मा कथं भवितुम् अर्हति? अतः विश्वनाथेन वामनस्य रीतिरात्मा काव्यस्य इति मतं खण्डितं। वामनमतं साहित्यदर्पणे एवम् उपस्थापितम्। एषा वर्तते पंक्तिः, यत्तु वामनेन उक्तं रीतिरात्मा काव्यस्य इति तन्न रीतेः संघटनाविशेषत्वात् संघटनायाश्च अवयवसंस्थानरूपत्वात् आत्मनश्च तद्भिन्नत्वात्। आत्मा यथा शरीरे करचरणादीनां अवयवानां संयोग विशेषाद् भिन्नः भवति, तथैव काव्येपि कश्चन अन्यः एव तत्त्वविशेषः आत्मत्वेन स्वीकर्तव्यः। एवं वामनस्य मतं विश्वनाथेन कटाक्षितम्। अतः परं आनन्दवर्धनस्य मतं निराकृतं विश्वनाथेन, ग्रहिलेन विश्वनाथेन आनन्दवर्धनस्य मतम् अपि समालोचितम्। भवन्तः विदन्ति आनन्दवर्धनाचार्यः अलङ्कारशास्त्रे ध्वनिप्रस्थानस्य प्रवर्तकः, तेन ध्वन्यालोकनामा चतुरुद्योतात्मकः ग्रन्थः प्रणीतः। तत्र काव्यस्य आत्मतत्त्वरूपेण ध्वनिः अर्थात् व्यङ्ग्यार्थः प्रतीयमानार्थः उक्तः। आनन्दवर्धनेन कथितं काव्यस्यात्मा ध्वनिः, काव्यस्य गुणालङ्कारदोषाभावविशिष्टस्य शब्दार्थयुगलस्य काव्यस्य आत्मा ध्वनिः अस्ति, व्यङ्ग्यार्थः वर्तते। यदि व्यङ्ग्यार्थः नास्ति तर्हि तत् काव्यं नास्ति, मृतम् अस्ति, आत्मरहितं वर्तते। तत् काव्यस्यात्मा ध्वनिः इति आनन्दवर्धनेन कथितम्। व्यङ्ग्यार्थः त्रिधा भवति, वस्तुरूपः, अलङ्काररूपः, रसादिरूपश्च। तत्र विभावादिभिः व्यज्यमानः स्थायीभाववादिरूपः रसादिध्वनिः भवति। अलङ्काराः ये सन्ति तेषां द्विधा दशा भवति, ते वाच्याः भवन्ति, यदा वाच्यदशायां तिष्ठन्ति तदा ते अलङ्काराः शब्दार्थयोः वर्तमानाः शब्दार्थद्वारा रसम् उत्कर्षन्ति। ते एव अलङ्काराः यदा व्यङ्ग्याः भवन्ति प्रधानरूपेण, वाच्यापेक्षया प्रधानरूपेण व्यङ्ग्याः भवन्ति, तदा ते ध्वनिशब्देन निगद्यन्ते। आनन्दवर्धनेन व्यञ्जनाव्यापारस्य माहात्म्यम् अभिहितं, यत् ये अलङ्काराः वाच्यदशायां काव्यस्य
शरीर शरीरम अपि भवितुम नार्हन्ति तेव ध्वन्यंगताम गताः पराम शोभाम आयान्ति शरीरीकरणम येषां न वाच्यत्वे व्यवस्थितम तेलंकाराः पराम छायां यान्ति ध्वन्यंगताम गताः एवं वाच्यापेक्षया प्राधान्येन व्यज्यमानाः अलंकाराः अलंकार ध्वनिः कथ्यते अलंकाराः यत्र एवं भवन्ति व्यंग्यार्थ रसादि रूपः अलंकार रूपः आभ्याम भिन्नः जह व्यंग्यार्थः स वस्तु रूपः कथ्यते यत्र स निषेध रूपः भवति विधि रूपः भवति क्वचित् विधि निषेधाभ्याम भिन्नस्व रूपः भवति अत्र आनंदवर्धनेन यदुक्तं काव्यस्य आत्मा ध्वनिः व्यंग्यार्थः अस्ति तत्र विश्वनाथः प्रश्नं समुत्थापयति असौ कथयति किं त्रिविधः यः ध्वनिः वर्तते अर्थात् वस्तुरूपः अलङ्काररूपः रसादिरूपः इति त्रिविधः अपि ध्वनिः काव्यस्य आत्मा भवता मन्यते अथवा केवलः रसादिरूपः रसादिरूपः एव व्यङ्ग्यार्थः काव्यस्य आत्मा मन्यते इति प्रश्नद्वयं करोति तत्र यदि आनन्दवर्धनेन उच्यते नहि त्रिविधोऽपि ध्वनिः काव्यस्य आत्मा यत्र वस्तुरूपः ध्वनिः सोऽपि वस्तुरूपोऽपि ध्वनिः काव्यस्य आत्मा अलङ्काररूपोऽपि ध्वनिः काव्यस्य आत्मा एवं रसादिरूपः अपि व्यङ्ग्यार्थः काव्यस्य आत्मा इति यदि स्वीक्रियते आनन्दवर्धनेन तर्हि विश्वनाथः कथयति तर्हि अतिव्याप्तिः भवति अतिव्याप्तिः नाम लक्षणस्य अलक्ष्येऽपि गमनं यथा कश्चित् गोः लक्षणं करोति गोः गौः का कथ्यते केनचिद् उक्तं यस्य शृङ्गं भवति स पशुः गौः तो श्रृंगरूपं यत् लक्षणं वर्तते तत् गोसु तु गच्छति लक्ष्ये गच्छति किन्तु अलक्ष्ये महिषादौ अपि गच्छति अतः लक्षणदोषः भवति अतिव्याप्तिः अलक्ष्येऽपि लक्षणस्य गमनं यदि त्रिविधा अपि ध्वनिः काव्यस्य आत्मा मन्यते तदा प्रहेलिकायामपि व्यङ्ग्यार्थः भवति वस्तुरूपः व्यङ्ग्यार्थः यथा एका प्रहेलिका वर्तते काचित् तरुणी अस्ति तस्याः कटिप्रदेशे कश्चन स्थितः अस्ति स मधुरं शब्दं करोति तरुणी या वर्तते सा तस्याः कंठे स्वकीयं हस्तं स्थापितवती तरुण्याः हस्तः तस्य कंठे संलग्नः अस्ति असौ यः वर्तते स तस्याः तरुण्याः कटिप्रदेशे तिष्ठति पुनः तरुण्या साकं शब्दम् अपि करोति वार्तालापं करोति एतादृशः कुत्र करोति यदा तरुण्याः तत्र गुरवः भवन्ति श्वश्रू भवति श्वशुरः भवति अन्येऽपि सर्वे सन्ति गुरवः तदानीम् एतादृशं धार्ष्ट्यं कश्चित् करोति अत्र प्रहेलिका अस्ति कश्चित् पृच्छति तरुण्या लिङ्गितः कण्ठे नितम्बस्थलमाश्रितः गुरूणां सन्निधानेऽपि कः कूजति मुहुः मुहुः तु गुरूणां सन्निधानेऽपि कः मुहुः मुहुः पुनः पुनः शब्दं करोति मधुरं प्रहेलिका अस्ति अस्य अत्र व्यङ्ग्यार्थः भवति घटः घटः अस्ति तरुणी या अस्ति सा जलम् आनयति घटः तस्याः कटिप्रदेशे वर्तते तत्र जलं वर्तते तेन घटः शब्दं करोति गुरवः तत्र सन्ति एवम् अत्र घटः तु घटरूपं वस्तु ध्वन्यते अत्र प्रहेलिकायां तादृशः चमत्कारः न भवति
तत्र बुद्धे व्यायामः कर्तव्यः भवति, तत्र रसः न भवति, सुकुमारमतीनां तत्र प्रवृत्तिः न स्यात्, विनेयानां तत्र प्रवृत्तिः न स्यात्। अतः शास्त्रकल्पम् एतत् जायते, एतत् काव्यं नास्ति। यतो हि काव्यस्य प्रयोजनं वर्तते कान्तासंमितोपदेशदानम्। आनन्दः श्रवणमात्रेणैव भवेत्, किन्तु अत्र आनन्दः न भवति, बुद्धिव्यायामः कर्तव्यः भवति, तर्हि प्रहेलिका काव्यं न वर्तते। एवम् अकाव्ये प्रहेलिकायां काव्यत्वं गच्छति। एवं काव्यस्यात्मा ध्वनिः इत्यत्र यदि आनन्दवर्धनेन त्रिविधा ध्वनि स्वीक्रियते तर्हि प्रहेलिकायाम् अतिव्याप्तिः भवति। किन्तु द्वितीयः पक्षः यदि मन्यते कि रसादिः एव ध्वनिः काव्यस्य आत्मा, तदा विश्वनाथः वदति ममापि एष वर्तते सिद्धान्तः। तर्हि सम्यक् भवान् वदति यत् काव्यस्य आत्मा वर्तते रसः एव। अत्र पुनः विश्वनाथः एकां शङ्कां समुत्थापयति, असौ वदति यदि रसः एव काव्यस्य आत्मा वर्तते तर्हि एका प्राकृतगाथा अस्ति हालकविकृता, तत्र वस्तु ध्वन्यते, तर्हि काव्यत्वं कथं स्यात्? सा गाथा वर्तते, तां गाथाम् उद्धरति विश्वनाथः। अत्तायत्थ निमज्जै इति प्राकृतभाषा वर्तते, अस्याः संस्कृतच्छाया अस्ति श्वश्रु रत्र निमज्जति, अत्राहं दिवसकं प्रलोकय मा पथिक रात्र्यन्ध शय्यायां मम निमङ्क्षसि। अत्र कश्चित् पान्थः काञ्चित् तरुणीं रात्रौ निवासं याचते, सायङ्कालः आगतः अस्ति, रात्रिं यावत् मया अत्र स्थातव्यं, भवती यत्र वासं ददातु, निवासं ददातु। तदनन्तरं तरुणी तं पान्थं समुत्तरति, उत्तरं प्रयच्छति, कथयति भवते वासस्तु दास्यते, किन्तु भवान् रात्रौ न पश्यति, मन्ये रात्रौ त्वम् अन्धः, तिमिररोगेण त्वं ग्रस्तः असि, अतः दिने एव चिष्टे दिने एव त्वां दर्शयामि, त्वं पश्य, अत्र अस्मिन् स्थाने मम श्वश्रुः निमज्जति, मम श्वश्रुः पत्युः या माता वर्तते सा वृद्धा जरत्तरा अस्ति, सा निमज्जति, निद्रा निमग्ना भवति। अत्र अस्मिन् स्थाने च अहं निमज्जामि, निद्रामग्ना अहम् अत्र भवामि इति दिवसकम्, अस्मिन् दिवसे एव प्रलोकय। तो हे रात्र्यन्ध, रात्रौ अन्ध, रात्रौ दर्शन शक्ति विकल, पथिक आवयो शय्यायां न निमङ्क्षसि, यतो हि दिने एव द्रष्टव्यम्, अतः यदि दिने एव भवता द्रष्टव्यं तदा एवं स्यात् यत् अस्माक आवयो शय्यायां तव पतनं न भवेत्। तो अत्र अहम्, अत्र श्वश्रुः, तत्र तव भविष्यति स्थानम्। एष वाच्यार्थः वर्तते, किन्तु तरुण्याः वक्त्र्याः नायिकायाः वैशिष्ट्येन अत्र व्यङ्ग्यार्थः प्रतीयते यत् अत्र अहं स्वपिमि, ममैव पार्श्वे त्वं रात्रौ उपभोगार्थं समागच्छ इति दिवसकं, कुत्सितं दिवसं पश्य, अत्र कन् प्रत्ययः कुत्सायां व्यङ्ग्यपक्षे, तो दिवसकं पश्य कुत्सितं दिवसं
अहमपि कथञ्चित् यापयामि, त्वमपि तथा कुरु, त्वं ममैव शय्यायाम् आगच्छ इति व्यङ्ग्यार्थः। तो निषेधः अस्ति यत्र, वाच्यार्थः न पतिष्यति, शय्यायाम् न आगच्छ, व्यङ्ग्यार्थः वर्तते शय्यायाम् आगच्छ। शय्यायाम् आगमन विधिरूपः यः व्यङ्ग्यार्थः अस्ति स वस्तुरूपः अस्ति, तेन चमत्कारः अत्र अनुभूयते। तर्हि अत्र वस्तुरूपस्य ध्वनेः सत्त्वेन काव्यत्वं कथं स्यात्, यदि वस्तुध्वनिस्थले काव्यत्वं न मन्यते इति आनन्दवर्धनः प्रष्टुं शक्नोति विश्वनाथं। तर्हि विश्वनाथः अत्र उत्तरं ददाति यत् नहि, अत्र वस्तुध्वनिना काव्यत्वं व्यवस्थापयितुं न शक्यते, अपि तु अत्र पर्यन्ते रसाभासः व्यज्यते। अत्र तरुण्याः नायिकायाः पान्थं प्रति रतिः अभिव्यज्यते, परपुरुषं प्रति एषा रतिः वर्तते, उपनायकं प्रति रतिः वर्तते, अतः रसाभासः एष वर्तते। त यत्र अनौचित्येन प्रवृत्ता रतिः भवति, उपनायकं प्रति यदि रतिः भवति, अथवा रतिः यदि नायिका नायिकयोः मध्ये एकस्मिन्नेव यदा रतिः तिष्ठति उभयस्मिन् न तिष्ठति, अथवा तिर्यग्विषयादि पशुपक्षिप्रभृतौ या रतिः वर्तते सा यदा वर्ण्यते तदा तत्र रसाभासः शृङ्गाररसाभासः भवति। एतत् स्वयमेव प्रतिपादितं वर्तते अग्रे विश्वनाथेन। उपनायकसंस्थायां मुनि गुरुपत्नीगतायां च बहुनायकविषयायां रतौ तथानुभयनिष्ठायां प्रतिनायकनिष्ठत्वे तद्वदधं पात्रतिर्यगादिगते शृङ्गारे नौ चित्यम्। एवं विश्वनाथेन अत्र प्रतिपादितं काव्यत्वम् अत्र अस्ति, किन्तु वस्तुध्वनिना नास्ति, अपि तु रसाभासवत्त एव अत्र वर्तते काव्यत्वम्। पुनः अग्रे एका शंका समुत्थापिता यत् ये प्रबन्धाः भवन्ति, प्रबन्धात्मकं यत् काव्यं भवति, तत्र कानिचन पद्यानि नीरसानि भवन्ति, तर्हि नीरसेषु पद्येषु काव्यत्वं कथं सिद्ध्येत्, यतोहि तत्र सरसत्वं नास्ति, सरसत्वाभावे कथं काव्यत्वं स्यात्। तर्हि तेन समाहितं यत् प्रबन्धव्यापी यः अङ्गीरसः भवति तेनैव प्रबन्धान्तर्गतानां नीरसानां पदानां सरसत्वम् अङ्गीक्रियते, अतः तेषामपि काव्यत्वं भवति। यथा एकस्मिन्नेव पद्ये कानिचन पदानि नीरसानि भवन्ति, किन्तु पद्यरसेनैव तानि पदानि सरसानि मन्यन्ते, तथैव प्रबन्धान्तर्गतानि नीरसानि पदानि प्रबन्धरसेनैव सरसानि स्वीक्रियन्ते इति विश्वनाथेन तत्र समाहितम्। एवं त्रिषु ध्वनिषु रसादिरूपः एव ध्वनिः यः वर्तते स एव काव्यस्य आत्मा स्वीकर्तव्यः। तो रसस्यैव काव्यात्मत्वे अनेकानि प्रमाणानि विश्वनाथः समुद्धरति। प्राचीनाः सर्वे उक्तवन्तः रसं विना काव्यं न भवति। सर्वप्रथमं भरतेन उक्तं नहि रसादृते कश्चिदप्यर्थः प्रवर्तते इति। एवं रसं विना विनेयानां राजकुमारादीनां प्रवृत्तिः काव्ये न भवति। गुडजिह्विकान्यायेन ते अत्र सुकुमारमतयः प्रवर्त्यन्ते। यथा कश्चन बालकः रोगशमनाय कटु औषधं न गृह्णाति, किन्तु यदा गुडेन सह तत् कटु औषधं प्रदीयते
तदा असौ सुखेन गृह्णाति। तथैव काव्यम सरसम सत् प्रवृत्तेः निवृत्तेश्च उपदेशम ददाति रामादिवत् प्रवर्तितव्यम् न रावणादिवत् इति। उक्तं वर्तते स्वादु काव्यरसोन्मिश्र वाक्यार्थम् उपभुञ्जते प्रथमा लीढमधवः पिबन्ति कटु भीषजम्। अग्निपुराणेपि प्रतिपादितं वाग्वैदग्ध्यप्रधानेपि रस एवात्र जीवितं। रसः एव तत्र जीवितं भवति काव्ये। यद्यपि शब्दार्थयोः वैचित्र्यं तत्र भवति। पुनः विश्वनाथेन प्रतिपाद्यते यत् व्यक्तिविवेककारेणापि कथितं काव्यस्यात्मनि संगिने रसादिरूपे न कस्यचित् विमतिः। एषा पंक्ति साहित्यदर्पणे लभ्यते। अत्र पाठभेदाः सन्ति। संगिने इति पाठः लभ्यते, तर्हि अर्थः भवति यत् संगः नित्यः अस्ति अस्मिन् इति संगिनी, अर्थात् काव्यस्य रसेन सह नित्यः संगः संबंधः वर्तते। स एव आत्मा वर्तते। काव्यस्य आत्मनि आत्मरूपे संगिनी नित्यसंबद्धे रसादिरूपे कस्यचिदपि आचार्यस्य विमतिः विवादः नास्ति इति संगिनी पाठः। क्वचित्तु अंगिनी इति लभ्यते। अंगी रसः भवति प्रधानरूपेण। अंगिनी प्रधानरूपे रसे आत्मत्वेन कस्यचन विवादः इति वर्तते। किन्तु एतत् पाठद्वयमपि समीचीनं न प्रतिभाति, यतोहि व्यक्तिविवेके संजिनी संज्ञा इति भवति। तत्र प्रसंगानुगुणः स एव पाठः। संगी यत्र वर्तते रसः, स केनचित् रसः ध्वनिशब्देन उच्यते, अनुमेयशब्देन उच्यते, अनुमितिशब्देन उच्यते, भुक्तिशब्देन उच्यते, एवं संज्ञायां विवादः अस्ति। किन्तु रसस्य संगीरूपः यः रसः अस्ति तस्य आत्मत्वे कश्चन विवादः नास्ति, संज्ञायां सा अस्ति विमतिः अस्ति इति अग्रे प्रतिपादितम्। एवम् अत्र रसस्य आत्मत्वे कस्यचन अपि विवादः नास्ति। ध्वनिकारः अपि स्वयमेव तत्र स्वीकरोति। असौ वदति वाच्यानां वाचकानां च यदौ चित्तेन योजनं रसादिविषयेणैतत् कर्म मुख्यं महाकवेः। रसादि विषयेन औचित्येन शब्दार्थादीनां योजनं कवेः मुख्यं कर्म वर्तते। मुख्या व्यापारविषयाः सुकवीनां रसादयः निबन्धने भाव्यं तैः सदैव तेषां निबन्धने भाव्यं तैः सदैवाप्रमादिभिः। नीरसस्तु प्रबन्धो यः सोपशब्दो महान् कवेः स तेना कविरेव स्यात् अन्येना स्मृतलक्षणः। पूर्वे विशृङ्खलगिरः कवयः प्राप्तकीर्तयः तान् समाश्रित्य न त्याज्या नीतिरीशा मनीषिणा। आनन्दवर्धनस्यापि रसः एव वस्तुतः मुख्यरूपेण काव्यात्मारूपेण स्वीकृतः वर्तते। अत एव उक्तं कवेः कर्म रसाभिव्यञ्जनं वर्तते। केवलम् इतिवृत्तस्य वर्णनेन इतिहासस्य वर्णनेन कवित्वलाभो न भवति। इतिहासज्ञानं तु इतिहासग्रन्थादेव भवति। न हि कवेरितिवृत्तमात्रनिर्वाहेन आत्मलाभः इतिहासादेरेव तत्सिद्धेः। एवम् आनन्दवर्धनोऽपि तथैव स्वीकरोति। एवं विश्वनाथः कथयति भवतः अपि मतं तथैव वर्तते। रसरूपः एव यः ध्वनिः वर्तते स एव काव्यस्य आत्मा मन्यते। भवन्तः अपि कथयन्ति, आनन्दवर्धनाचार्याः अपि कथयन्ति यत् वस्तुध्वनि अलङ्कारध्वनिश्च रसे एव पर्यवसन्नौ भवतः। एवं विश्वनाथः
रसादिध्वनेव काव्यात्मत्वं प्रतिपादयति। पुनः अग्रे गत्वा आनंदवर्धनस्य मतं कटाक्षयति दुराग्रहेण यत् पूर्वं तु भवता उक्तं काव्यस्य आत्मा ध्वनिः अस्ति, व्यंग्यार्थः अस्ति, किन्तु द्वितीयायां कारिकायां उक्तं यत् अर्थो यः सहृदयश्लाघ्यः काव्यात्मेति व्यवस्थितः वाच्य प्रतीयमानाख्यौ तस्य भेदौ उभौ स्मृतौ। विश्वनाथः पृच्छति यत् पूर्वम् उक्तं काव्यस्य ध्वनिः व्यंग्यार्थः आत्मा अस्ति, अग्रिमायां कारिकायाम् उच्यते कि यः सहृदयश्लाघ्यः अर्थः काव्यस्य आत्मा निश्चितः अस्ति तस्य द्वौ भेदौ भवतः, एकः वाच्यरूपः भेदः अपरश्च प्रतीयमानरूपः भेदः। तर्हि अत्र स्ववचनविरोधः वर्तते भवतः, यतः प्रतीयमानरूपः यः अर्थः व्यङ्ग्यरूपः यः अर्थः काव्यात्मा उक्तः तस्य वाच्यरूपस्तु भेदः कथमपि न सम्भवति। व्यङ्ग्यस्य वाच्यरूपः भेदः क्वचिदपि न प्रतिपादितः, एवं काव्यात्मनः व्यङ्ग्यार्थस्य वाच्यत्वं वदता भवता स्ववचनविरोधादेव पराजितं पराजयः अधिगतः। एवम् आनन्दवर्धनस्य मतं विश्वनाथेन समालोचितम्। वस्तुतः अत्र दुराग्रहः वर्तते, द्वितीया या कारिका वर्तते तत्र लोचनं द्रष्टुं शक्यते, ध्वन्यालोकलोचनं कीदृक् व्याख्यानं करोति। असौ कथयति यदा काव्यस्य शरीरम् इति शरीरशब्दस्य प्रयोगः क्रियते शब्दार्थौ शरीरं, तत् शरीरशब्देन स्वयमेव जिज्ञासा भवति यत् यत्र केनचित् आत्मना भाव्यं तत्र शब्दभागः यः अस्ति स शब्दभागः आत्मा वक्तुं न शक्यते, शब्दभागः आत्मा वक्तुं न शक्यते, स्थूलः अस्ति। एवम् अर्थभागः यः वर्तते सोपि अर्थत्वेन सर्वः अर्थः काव्यात्मा वक्तुं न शक्यते, अन्यथा तु सर्वत्र शास्त्रेषु काव्यत्वस्य प्रसक्तिः स्यात्, अर्थस्तु भवत्येव। अतः कश्चन अर्थविशेषः एव काव्यस्य आत्मा अस्ति, स अर्थः कः अस्ति, सहृदयश्लाघ्यः, यम् अर्थं सहृदयाः श्लाघन्ते, यम् अर्थं ज्ञात्वा सहृदयाः आनन्दम् अनुभवन्ति, असौ सहृदयश्लाघ्यः अर्थः काव्यस्य आत्मा अस्ति इति पूर्वेषाम् आचार्याणां ध्वन्यालोकतः पूर्वेषाम् आचार्याणां मतं भवितुम् अर्हति। तत्र सहृदयश्लाघ्यः यः अर्थः अस्ति तस्य द्वौ भेदौ अर्थात् द्वौ अंशौ भवतः, एकः वाच्यरूपः अंशः, एकः प्रतीयमानरूपः अंशः। तत्र वाच्यरूपः अंशः यः वर्तते स तु आत्मा न मन्यते, किन्तु प्रतीयमानरूपः एव अर्थः आत्मा मन्यते इति अग्रे कारिकायामपि प्रतिपादितं। तत्र वाच्यः प्रसिद्धो यः प्रकारैरुपमादिभिः इत्यादि प्रतीयमानम् एव काव्यात्मत्वेन प्रदर्शितम्, एवं ध्वन्यालोकलोचने एवं व्याख्यातम्। इदमेव सिद्धान्तभूतं वस्तुतः वर्तते, यतः पूर्वम् आनन्दवर्धनेन काव्यस्यात्मा ध्वनिः इति उक्तं, तस्य सम्बन्धः यत्र न करणीयः। इदानीं काव्यस्यात्मा व्यङ्ग्यार्थः अस्ति इति आनन्दवर्धनेन व्यवस्था न कृता, अत्र व्यवस्थितः इति शब्देन प्रयुज्यते, व्यवस्था सञ्जाता अस्य इति व्यवस्थितः, तो सहृदयश्लाघ्यः अर्थः काव्यस्य आत्मा अस्ति इति व्यवस्था प्राक्तनानाम् आचार्याणां मन्ये सञ्जाता, तस्य चर्चा क्रियते, न तु स्वयं कथितस्य काव्यात्मनः व्यङ्ग्यार्थस्य द्वैविध्यम् अत्र प्रतिपाद्यते। एवम् अत्र बहुधा तत्र व्याख्यातं वर्तते इति भवन्तः तत्र ध्वन्यालोकलोचनतः विशेषरूपेण ज्ञातुं शक्नुवन्ति।
किन्तु विश्वनाथेन आनन्दवर्धनस्य यत् मतम् आलोचितं तस्य उपसंहारः अयमेव वर्तते यत् आनन्दवर्धनः द्वितीयायां कारिकायां विश्वनाथानुसारेण पूर्वप्रतिपादितस्य काव्यात्मनः व्यङ्ग्यार्थस्य वाच्यतारूपं भेदं करोति इति तत् वचने विरोधः वर्तते। एवं त्रिविधायपि ध्वनि काव्यस्य आत्मा स्वीकर्तुं न शक्यते। इत्थम् आनन्दवर्धनस्य लक्षणं विश्वनाथेन समालोचितम्, एतत् अत्र प्रतिपादितं वर्तते। पुनः पूर्वाचार्याणां मतस्य समालोचनावसरे कुन्तकस्यापि मतं निराक्रियते विश्वनाथेन। कुन्तकः अलङ्कारशास्त्रस्य एकः मान्यः आचार्यः, अनेन अलङ्कारशास्त्रे वक्रोक्तिप्रस्थानं प्रवर्तितं, तेन उक्तं वक्रोक्तिः काव्यजीवितम्। वक्रोक्तिशब्देन अत्र चमत्कारिणी काचन विचित्रा अभिधा अभिप्रेता। लोके शास्त्रे च या कथनस्य शैली वर्तते, रीतिः वर्तते, तद्भिन्ना चमत्कारिणी उक्तिः काव्ये भवति। शब्दार्थरूपस्य काव्यस्य प्राणाः आत्मा वक्रोक्तिः वर्तते। अत्र विश्वनाथः कुन्तकस्य मतं समालोचयति। समालोचयन् स वदति यत् वक्रोक्तिः अलङ्काररूपा वर्तते, चमत्कारिणी उक्तिः इति कुन्तकेनापि स्वीकृतं वर्तते कि वैदग्ध्यभङ्गी भणितिः एव वस्तुतः शब्दार्थयोः अलङ्कृतिः वर्तते अलङ्कारः। वक्रोक्तेः षड्भेदाः तेन प्रतिपादिताः। ये भेदाः सन्ति तत्र अलङ्काराः आगच्छन्ति, यथा वर्णविन्यासवक्रत्वं। वर्णविन्यासवक्रतायां शब्दालङ्कारः समायाति। एवम् अन्ये षट्प्रकाराः, पञ्चप्रकाराः, एवं वर्णविन्यासवक्रता एवं कृत्वा वक्रतायाः ये प्रकाराः प्रतिपादिताः, तेन सिद्ध्यति स्वयं यत् वक्रोक्तिः अलङ्कारः वर्तते। अलङ्कारस्य सम्बन्धस्तु शब्दार्थरूपेण शरीरेण वर्तते। तत्र अलङ्काराणां काव्यात्मत्वं कथं स्वीकर्तुं शक्यते? अलङ्कारा हि काव्यस्य शरीरमपि भवितुं नार्हन्ति। तर्हि एते आत्मपदे कथं प्रतिष्ठापयितुं शक्यन्ते इति विश्वनाथस्य आशयः। एवं कुन्तकमतस्य खण्डनं विहितम्, एवम् अग्रे भोजमतस्य खण्डनं विहितम्। तत्र भोजेन सरस्वतीकण्ठाभरणे काव्यस्य इदं स्वरूपं प्रयोजनेन सह प्रतिपादितम्। अदोषं गुणवत् काव्यम् अलङ्कारैरलङ्कृतं रसान्वितं कविः कुर्वन् कीर्तिं प्रीतिं च विन्दति इति। अनेन श्लोकेन काव्यस्य स्वरूपम् अपि सूचितम्, एवं काव्यस्य प्रयोजनम् अपि प्रतिपादितम्। कविः यः भवति स रसेन युक्तं दोषरहितं सगुणम् अलङ्कारैः अलङ्कृतं काव्यं यदा करोति तदा असौ कीर्तिं विन्दति, यशः विन्दति, एवं प्रीतिम् आनन्दं च विन्दति। आनन्दम् अयं प्राप्नोति यावत् तस्याः कीर्तिः तिष्ठति तावत् असौ स्वर्गलोके महीयते, आनन्दं प्राप्नोति। अथवा कविः इति पदेन सहृदयस्यापि ग्रहणं कर्तव्यं, तर्हि कविः कीर्तिं प्राप्नोति, सहृदय प्रीतिं प्राप्नोति। तो एतत् यत् लक्षणं वर्तते तत् तथैव निराकरणीयं यथा मम्मटस्य काव्यलक्षणं निराकृतं। दोषगुणादीनाम् उपादानम् अत्र न कर्तव्यं, यतोहि एते दोषाः ये सन्ति ते काव्ये अपकर्षाधायकाः सन्ति, गुणादयः उत्कर्षाधायकाः सन्ति। तत् स्वरूपाधायकानां धर्माणां काव्यलक्षणे सन्निवेशः कर्तव्यः। एवम् एतदपि मतं निराकृतम्।
अस्मिन् तृतीये पाठे वामनस्य मतम् आनन्दवर्धनस्य मतम् कुन्तकस्य मतम् भोजस्य च यत् मतम् वर्तते काव्यविषयं तत् साहित्यदर्पणकृता विश्वनाथेन समालोचितं तस्य सारांशः सारभागः अत्र भवतां पुरस्तात् मया विन्यस्तः अयं पाठः पूर्णताम् एति